स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः खलु तया याज्ञसेने विवाहम् पार्थप्रीत्यै पुनरपि मनागास्थितो हस्तिपुर्यां सशक्रप्रस्थं पुरमपि विभो संबुधायागतो भूः भद्रां भद्रां भवदवरजां कौरवेणार्थ्यमानां त्वद्वाचातामहृतकुहनामस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सद्यभामासहायः तत्र क्रीडन्नपि च यमुनाकूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमखाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्तीम् सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरसते देवसन्तर्दनाद्याः तत्सोदर्या वरद भवतः सापि पैतृष्वसेयी पार्थाद्यैरव्यकृतलवनं तोयमात्राभिलक्ष्यम् लक्षं छित्त्वा सफरमवृथा लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोषत्वं सुरपतिगिरा भौमदुश्चेष्टितानि स्मृतायातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामामुपवनमिवारातिभवनं विभिन्दन् दुर्गानि त्रिजितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुधा शोणितपुरम् मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुरपतते सचक्रे चक्रेण प्रदलितशिरामङ्क्षुभवता चतुर्दन्तैर्दन्तावलपतिभिरिन्धानसमरं रथाङ्गेन छित्त्वा नरकमकरोस्तीर्ण नरकम् स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिघयितनागान् निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलम् भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवं शक्रार्जैर्महितः समदयितयाज्जुस्त्रीषु दत्तक्रिया श्रुत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोषयीदृशीति व्याख्यातुमेवाकृता कल्पद्रुं सत्यभामा भवनभुविसृजन् द्व्यष्टसाहस्रयोषा स्वीकृत्य प्रत्यगारं विहितबहुवपुर्लाळयन् केलिभेदैः आश्चर्यान्नारदालोकितविविधगतिस्तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेश।